इंद्रियार्थानाम् इंद्रियेभ्यः परायर्थाय ते व्यष्टपरं मनः मनसस्तु परा बुद्धिरात्मा मनः महान् परः महतः परमव्यक्तम् इत्यादि अस्मिन् मन्त्रे महतः परमव्यक्तम् अव्यक्तात् पुरुषः परः इति वचनात् अत्र अत्र विश्वोत्तीर्णत्वे अर्थात विश्वास्तरवस्मात् तरवस्मात् उत्तरत्व प्रतिपादने अस्य तात्पर्यं नास्ति। पुरुषस्य कृत्स्न जगद अपेक्षया वस्तु प्रतिपादनार्थम् इंद्रियेभ्यः अत्र विश्वस्मात् अत्र विश्वास्मात् उत्तरत्वं परापरभावः कथं वर्तते तत्र वैदिकः अस्मिन् विश्वस्मात् इन्द्र उत्तर इति मन्त्रस्य उदाहरणं दीयते। सर्वस्मात् परः पुरुषः इति एतावद् एव वक्तव्यत्वेन इन्द्रियार्थादीनं परापरभाववर्णनवैयर्थ्यप्रसङ्गात् यदि सर्वेभ्यः परः पुरुषः इत्येव उच्यते तर्हि परापरभाववर्णनवैयर्थ्यप्रसङ्गात् एवमेव साक्षात् कथं न वदति श्रुतिः यत् इन्द्रियेभ्यः परायता इन्द्रियम् आरभ्य अव्यक्तपर्यन्तेभ्यः सर्वेभ्यः परतरः पुरुषः त्वनेनैव सम्पूर्णं स्तुतिः एवम् एव अभिधातुमर्हति। एकैकस्य क्रमशः इन्द्रियेभ्यः परार्भेभ्यस्य परं मनः मनसस्तु परा बुद्धिः बुद्धिरात्मा मनः परा इति परापरभावः तत्र प्रधानरूप एव वाच्यम्। तो वशीकर्तव्यताया तत्र अन्योन्य उत्तरत्र परत्वापरत्व पौर्वापर्यं वशीकारः इंद्रियेभ्यः परं मनः मनसा इंद्रियाणि वशीक्रियन्ते बुद्ध्या मनः वशीक्रियते बुद्धिः आत्मा ये महान् महत्तत्वेन बुद्धिः वशीक्रियते अव्यक्तेन महत्तत्वं वशीक्रियते एवं पूर्वापर्य प्राप्य व्यतिरिक्ता वशीकार्य तारतम्येन इहापि परापरभावेन विवेचिता सांख्या सामान्येन तत्प्रतिविज्ञानाश्च सांख्य तंत्र सिद्धत्य सिद्ध तत्वेन तत्वेति तत्वेषु अंतर्गणिकभेदेन संख्या संख्या साम्योपपादन संभवेपि श्रुतिविभाजक उपाधिभिः असंख्य भीः असंख्या साम्या संभवात् असंख्य असाम्या संभवात् किंच परापर भाव विवेचनस्य प्रकृतां वशीकार्यतां विना विषयान्तरं न पश्यामः। ननु तत्तदुपासना फलभूत रूपत्वात् अल्पीय तत्तद उपासना फलभूयस्त्व अल्पीयः सत्यं सद विषयः स्यात् दश मन्वन्तराणि तिष्ठन्तीन्द्रिय चिन्तका ये प्रसिद्धं वर्तते ये रामचन्द्रमहाभाग महाभारतस्य ये श्लोकः प्रसिद्धं वर्तते दशमन्वन्तराणि जी दशमनन्दग्रिमाः दशमन्वन्तराणि इह तिष्ठन्ति इन्द्रियचिन्तकाः इंद्रिय इंद्रियात्मवादिनः दशमन्वन्तरपर्यन्तं स्थास्यन्ति। भौतिकास्तु शतं पूर्व अत्र मनवन्तराणि इत्यनेन क्वचित् संवत्सराणि अपि पाठः वर्तते। भौतिकास्तु शतं पूर्णं सहस्रं त्वाभिमानिका बौद्धा दशसहस्रं तु तिष्ठन्ति विगतज्वराः। तो अत्र ये मन्यन्तराणि मनवन्तराणि वा लिखितम्। बौद्धाः दशसहस्रं तु तिष्ठन्ति विगतज्वरा पूर्णं शतसहस्रं तु तिष्ठन्ति व्यक्तचिन्तया चिन्तकाः पुरुषं निर्गुणं प्राप्य कालसंख्या न विद्यते। एवं पौर्वापर्यम् उपास्यपासकं तारतम्येन अपि इंद्रियात्मकत्वम् इंद्रियात्मत्वम् आरभ्य और पुरुषात्मत्व पर्यन्तानां पौर्वापर्यं विद्यते। नहीं अत्र मया तु क्वचित् पूर्णवर्षसहस्राणि इति लिखितं क्वचित् वर्षसहस्राणि अत्र मनवन्तराणि इति लिखितम्।
तो भवतां मते मन्वन्तराणि अप्पय्यदीक्षिणे मन्वन्तरम् इति लिखितं पाठः मन्वन्तराणि सहस्राणि वर्षाणि वा? आचार्य मूलपाठे मन्वन्तराणि अस्ति चेत् स्वीकार्यं। यदि वर्षाणि 10 सहस्राणि केवलं तु अतिलघुभूतानि भवन्ति। मन्वन्तरसहस्राणि मन्वन्तरसहस्रमन्वन्तरपर्यन्तम् इन्द्रियात्मवादिनः तिष्ठन्ति इत्येव स्तः महाभारतोक्तिः वर्तते भृशम् उदाह्रियते जनैः किञ्च परस्पर बौद्धा 10,000 तु तिष्ठन्ति विगतज्वराः अत्र यदि 10,000 मन्वन्तरपर्यन्तं बौद्धाः तिष्ठन्ति तो अस्य तु बौद्धाधिकारः बौद्ध किं बौद्धावतारः यथा अस्माभिः कलि द्वितीये चरणे भाव्यते तो तत्तु अग्रिमे मन्वन्तरे आसमन्तात् बौद्धावतार एव उपमन्तव्यः अत्र विसङ्गतिः आय तत्र बुद्धौ तादात्म्यभावापन्नाः ते 10 मन्वन्तराणि तिष्ठन्ति। अतः बुद्धि तादात्म्ये एव तात्पर्यमस्ति आचार्य। अच्छा बुद्धि तादात्म्यम् अत्र ये बुद्धावतार अत्र नाभिप्रेत तत्र तात्पर्यतया तदेव ग्राह्यम्। अव्यक्तलयः तेषां तत्र अव्यक्तलयतया तेषां कीदृशी स्थितिः तत्रैव तात्पर्यम्। अवतारास्तु भवन्त्येव प्रति तत्र चतुर्दश चतुर्युगी अस्ति तत्र अवताराणां प्रतिक्रमो भवतु। अत्र तु वैज्ञानिकी दृष्टिः अस्ति अव्यक्तलये सति तत्तत् स्थानेषु स्थिताः तादृशकालपर्यन्तं तत्र अव्यक्तीभूता भवन्ति। बौद्धा 10,000 तु तिष्ठन्ति विगतज्वराः पूर्णं 1,000 तु तिष्ठन्ति अव्यक्तचिन्तका बौद्धेभ्योऽपि दशगुणितं भवति अव्यक्तचिन्तकानाम् अवधिः ततोपि अधिकं पुरुषं निर्गुणं प्राप्य कालसंख्या न विद्यते निर्गुणं पुरुषं प्राप्य कालसंख्या न विद्यते तो मन्ये अत्र बौद्धा 10,000 इति उक्ते बौद्ध बुद्धितत्त्वपरिमिताः बुद्धितत्त्वपरिमिता नैयायिकादयः तेषां प्रसङ्गः बौद्धावतारस्य एवम् आचार्य। परा उच्यन्ते तत्र तत्र यच्छेदवाङ्मनसि प्राज्ञा तद्यच्छेदज्ञानात्मनि ज्ञानमात्मनि महती निश्चेदष्टान्तो आत्मनि इति युधिरेव अग्रे दर्शयति इदाग्रे पठ्यते भोबीजी जी सावजरा नैवं मनसः इन्द्रियेभ्यः पृथक् गणना भावेन भूततन्मात्रापेक्षा निकटत्वेन तद्विषयत्वे अर्थेभ्यश्च परमना इत्यस्य अनुपत्तेः एतेन कारणत्व निबन्धनं भोक्तारं प्रत्यन्तरङ्गत्व निबन्धनं वा परत्ववचनम् इत्यपि शङ्का निरस्ता इन्द्रियाणाम् अहङ्कारिकत्वे इन्द्रियेभ्यः पराह्यर्था इत्यस्य भौतिकत्वे अर्थेभ्यश्च परं मनः इत्यस्य चानुपत्तेः इन्द्रियेभ्यो अर्थानाम् अन्तरङ्गत्वे तद्भावे च तयोरेवा अनुपत्तेः तस्मात् इन्द्रियेभ्यः तद्विषयवशीकार्यत्वे पराः वश्येन्द्रियस्यापि विशेषसन्निधौ इन्द्रिय विजृम्भणात् तेभ्यो मनः परं मनसि विषयध्यानप्रवृत्तौ विषयासन्निधानेऽपि रागादि विजृम्भणात् तस्मादपि बुद्धिः परा अध्यवसायाभावे मनसो अकिञ्चित्करत्वात् ततोऽपि अयात्मा व्यवसायः किं भवति जी समझ अध्यवसायः जानाति अध्यवसायः निश्चय जी निश्चय बुद्धि निश्चयात्मिका भवति मनः संकल्पविकल्पात्मका भवति तो विकल्पात्मकः मनः अध्यवसायात्मिके निश्चयात्मिकायाः बुद्धेः
असति बुद्धेः बुद्धिं विना तस्य अकिंचित करत्वम जी। ततोपि आत्मा परः ततोऽपिरात्मा परः सर्वस्यापि विषयप्रवृत्तेरात्मा इच्छाय तत्त्वात् तत एवात्मा अनुरपि महानिति विशेष्यते तस्मादपि शरीरं परं तदाय तत्त्वा। आयत्तत्वात् जी। सर्वस्य सर्वस्यापि यानी तस्मात् समुत्पन्न पठ्यतां पुल्लिंग जी। तदाय तत्त्वात् सर्वासामपि पुरुषप्रवृत्तीनां तस्मादपि परः सर्वान्तर्यामी सर्वप्रेरकः परिपूर्णः शिव इति इन्द्रियादयो वशीकार्यतायाम् उत्तरोत्तरं परा उच्यन्त इत्येव युक्तम् इति दर्शयति च इति सूत्रशेषं व्याजष्टे तदिति वशीकार्यत्वे यदुत्तरोत्तरं परत्वम् उक्तं तदीयं कठवल्लीश्रुति एवाग्रे दर्शयति यत् यच्छेद वाङ्मनसि प्राज्ञस्तच्छेद ज्ञान आत्मनि ज्ञान ज्ञान तद्यच्छेद ज्ञान आत्मनि जी। यच्छेद वाङ्मनसि प्राज्ञस्तद्यच्छेद ज्ञान आत्मनि ज्ञानमात्मनि महति नियच्छेद तद्यच्छेद आत्म तद तदच्छेद शांत आत्मनि इति मंत्रेण दर्शयति इत्यर्थः। अस्य मंत्रस्य अयमर्थः वागुपलक्षित सर्वज्ञान साधनेन्द्रिय जातं मनसि यच्छेत बाह्येन्द्रिय व्यापकत्वम् उत्सृज्य मनोमात्रेणावतिष्ठेत विषय विकल्पाभिमुखं तन्मनः आत्मनि निश्चितायां बुद्धौ विषय दोषाध्यवसाय रूपायां नियच्छेतां बुद्धिं महति प्रत्यगात्मनि नियच्छेत तदुपादेयता विषयां तत्प्रवाणां कुर्यात् तं च प्रत्यगात्मानं निरुपप्लवे परमात्मनि यच्छेत तच्छेषता प्रतिपत्तिं कुर्यात् इति कथम अयम अर्थो लभ्यत इति चेत् पूर्वापरपरामर्शेन वागादिशब्देषु छान्दसव्युत्पत्त्याश्रयणात्। अग्रे भी पठाएं स्वामी जी। यत्पर्यन्तं पठितं भवतः अतः विषयशरीरयोरिह अग्रहणम् अतः विषयशरीरयोरिह अग्रहणम् इति पूर्वपक्षः। केवलं विषयसन्निधान परिहरण रूपं विषयवशीकरणं हि व्युत्थानकालेऽपि कर्तव्यम् हितमितमेध्यासन रूपं विषय शरीरम् इत्यनेन अत्र पूर्वपक्षेण शरीरम् इत्यनेन स्थूलशरीरम् एव गृहीतं तत्र इन्द्रियाणां वशीकार्यतया शरीरवशीकरणं व्युत्थानकाले हितमित और मेध्यासन रूप शरीर वशीकरणं व्युत्थानकाले तु कर्तव्यं न योगग्रहणे इति अथ इन्द्रियादीनां वशीकार्यतायां परत्वे दर्शयति इन्द्रियेभ्यः परा हि अर्थाः लिंगोपन्यासस्य ततो लिंगोपन्यासस्य न वैकल्यं लिंगस्य उपन्यासः सर्वेन्द्रियाणां वशीकार्यतायां परत्वे दर्शयति च तत्र लिंगोपन्यास परत्वात् परत्वस्य लिंगोपन्यासस्य न वैकल्यं स्थालीपुलागन्यायेन लिंगोपन्यास दर्शनात्। इदानीं स्थालीपुलागन्यायः अत्र कुतस्मात् आगतः? स्थालीपुलागन्यायेन किं भवति? अत्र प्रयाजे कृष्णभञ्जुहोति इति दर्शनलिंगात् प्रयाजे कृष्ण ये प्रयाजे ये प्रयाज याज अनुयाज इत्येषां तत्र प्रयाजे कृष्णलं जुहोति कृष्णलम् अत्र अस्य कर्पात्रस्वामी चरणानां मते कृष्णलं सुवर्णशकलम् और
अन्यत्र कृष्णलम एक कृष्णल गुंजा परिमितम अविः यद्वा कृष्णलम गुंजा गुंजा फलम है ये गुंजा फलम भवति अर्धम रक्तम अर्धम पीतम अर्धम रक्तम अर्धम कृष्णम तो एवं विधम फलम एव कृष्णलं जुहोति यस्मिन्नेव ग्रन्थे क्वचित् कृष्णलम् इति कृष्णतिलम् इति लिखितम् लिङ्गदर्शनादिति समर्थानन्तरं तत्र ऐन्द्राग्निमेकादशकपालं निर्वपेद् यस् सञ्जातायुः इत्यादौ वैदिक्या इति कर्तव्यतायाः लिङ्गं न दृश्यते तत्र लौकिकम् अङ्गजातं स्यादिति शङ्कां लिङ्गहेतुत्वाद् अलिङ्गे लौकिकं स्यादिति सूत्रेण भाव्यलिङ्गस्य पूर्वत्वाचोदना शब्दसामान्याद् एकेनापि निरुध्येत यथा स्थालीपुलाकेन यदा स्थालीपुलाके स्थाल्याम् एकम् एव स्थितं विक्लिप्तम् इति वीक्ष्य इति परीक्ष्य सर्वाणि अपि तण्डुलानि विक्लिप्तानि अर्थात् साधितानि कोमलानि जातानि इति अनुमीयते एवमेव लिङ्गहेतुत्वाद यत्र हि लिङ्गं न दृश्यते तत्र लौकिकम् अङ्गजातं स्यात् लिङ्गहेतुत्वाद अलिङ्गे लौकिकं स्यात् वेदेषु यत्र लिङ्गं न दृश्यते वैदिकेषु वाक्येषु तत्र लौकिकं लिङ्गं स्यात् इति सूत्रेण उद्भव्यलिङ्गस्य पूर्वत्वात् चोदना शब्दसामान्याद् एकेनापि निरुध्येत यथा स्थालीपुलाकेन इति सूत्रेण तत्रैव वर्णितत्वात् स्पष्टं भवति न वा भोबीजी? नहीं समझना। अच्छा ये स्थौर्यादिषु वैदिक वा स्थौरी कश्चित् यष्टिर्भवति तस्मिन् वैदिकी इति कर्तव्यता वर्तते त्रिप्रकारः याजः अनुयाजः प्रयाजः प्रयाजे तस्य अंगत्वेन प्रयाजं भवति तस्मिन् कृष्णलं जुहोति कृष्णलं नाम सुवर्णशकलं यद्वा सुवर्णपरिमितम् अविः जुहोति गुंजा परिमितं सुवर्णं जुहोति यद्वा गुंजामेव तावद् जुहोति अत्र लिङ्गदर्शनात् यत्र यत्र वैदिक्याः इति कर्तव्यतायाः लिङ्गं न दृश्यते तत्र लौकिकम् अङ्गजातं स्यात् लोकरूढ्या यत्र लिङ्गं भवति तदैव लिङ्गं तत्र स्वीकार्यम् इति मीमांसायाः सिद्धान्तं वर्तते तत्र कथमेतत् पालीपुलाकन्यायेन सूत्रेण तथैव वर्णितत्वात् परमात्मनो वशीकार्यत्वम् उपासनाफलं निवृत्तिपर्यन्तम् इन्द्रियादि नियमना विच्छेद सिद्ध्यर्थम् परमात्मनः अपि वशीकार्यत्वं परमात्मनः वशीकार्यत्वं तत्र न उक्तं तत्र लिङ्गं तत्र वशीकार्यत्वलिङ्गेन परमात्मा पुरुषात्मा पराग परं किञ्चित् सा काष्ठा सा परागतिः इत्युक्त्या परमात्मनः वशीकार्यत्वम् उपासनाफलं निवृत्तिपर्यन्तम् इन्द्रियादि नियमाना विच्छेद सिद्ध्यर्थम् परमात्मनः अव्यक्तात् परतरस्य परमात्मनः परस्त्वं परमवशीकार्यत्वम् इन्द्रियादिभ्यः इन्द्रियादि नियमन अविच्छेद सिद्ध्यर्थम् अर्थात् इन्द्रियादीनां नियमनात् उत्तरोत्तरं मनोबुद्धिमात् अहङ्कार इत्यादि तारतम्येन अव्यक्तादितारतम्यस्य परमात्मनः सर्वातीतत्वम् अत्र सिद्ध्यति लिङ्गमिन्द्रियाणां वशीकार्यतायाम् उत्तरोत्तरपरत्वे लिङ्गं तन्नियमनं क्रमवचनम् एव अग्रे कथ्यताम् स्थूलसूक्ष्मतरक्रमेण इव उपायोपदेशस्य लक्ष्यभेदाभ्यासादिषु दृष्टत्वात् लक्ष्यभेदादि अभ्यासः ज्ञायते भवति जी स्वामी जी ना। लक्ष्यभेदाभ्यासः भवति स्थूल सूक्ष्मतर स्थूलं भवति यथा अर्जुनादीनां
लक्ष्यवेदः अर्जुनः बाल्यावस्थायां द्रोणाचार्यस्य द्रोणाचार्यात् धनुर्विद्याम् अध्येति स्म, धनुर्वेदम् अध्येति स्म। तदानीं तेन पृष्टे सति पत्रवृक्षे शाखायां काचित् ये बलितः तस्य किं पक्षी पक्षी इत्यस्य प्रतिकृतिं लम्बायमानां दृष्ट्वा सर्वो जनः कश्चित् वृक्षं अवलोकयति, वृक्षं पश्यति, कश्चित् शाखां पश्यति, कश्चित् अन्यत् किमपि पश्यति, कश्चित् वृक्षस्य तत्र रेः अर्थात् वृक्षस्य तत्र स्थूलभागं पश्यति, कश्चित् पक्षी पश्यति, कश्चित् किन्तु अर्जुनः पक्षिणः यद् वैर्खव्यं तस्य अक्षिमात्रं पश्यति। तो एवमेव स्थूल सूक्ष्म सूक्ष्मतरक्रमेण उपाय उपदेशस्य लक्ष्यवेदाभ्यासादिषु दृष्टत्वा लक्ष्यवेदाभ्यासे एवमेव क्रियते। स्पष्टं न वा? जी काव्यचरण भवति। तस्माद् इन्द्रियेभ्यः परा ह्यर्था इत्यादि सन्दर्भः अर्थानाम् अर्थम् आरभ्य अतीव स्थूलम् अर्थ इन्द्रियादीन् आरभ्य उत्तरोत्तरं वशीकारतारतम्येन सर्वान्ते पुरुषस्य पुरुषात्मपरा परं किञ्चित् सा काष्ठा सा परागतिः इत्यत्र अवसीयते। अस्य शास्त्रार्थस्य किं प्रयोजनं? वादिना यत् सिद्धान्ततस्तु अव्यक्तात् परतरः किं भवति? शरीरम् एव भवति। शरीरम् एव अस्मिन् परमात्मनः वशीकार्यत्वम् अस्य उपासनाफलत्वं प्रोक्तम् और अन्येषां मते केवलं महत्तत्वमेव अस्य महत्प्रधानमेव अस्य तात्पर्यं वर्तते। सांख्यसूत्रे तु मन्ये अस्य उदाहरणं वर्तते। शरीरातिरिक्तेषु इन्द्रियादिशब्दैर्गृहीतेषु परिशिष्टं शरीरम् अव्यक्तपदेन ग्राह्यम् इति युक्तम् इति उपसंहरति। ततो व्यक्त इति उत्तरसूत्रार्थ व्यावर्त्यां शङ्कां दर्शयति। शङ्कादौ शङ्कां प्रदर्श्य उत्तरसूत्रेण तस्य व्यावर्तनं भवति। उत्तरसूत्रं किं? तदर्हत्वात्, सूक्ष्मं तु तदर्हत्वात्। इतागे पठ्यतां सूक्ष्मपदं व्याचष्टे सूक्ष्ममिति अव्यक्तम् उच्यते। जी सूक्ष्मपदं व्याचष्टे सूक्ष्म इत्यव्यक्तमुच्य सूक्ष्मम् इत्यव्यक्तम् उच्यते इति अव्यक्तम् अतीन्द्रियं प्रधानं सांख्याभिमत प्रधान निर्देशके पूर्वसूत्रात् अनुमानिक पदे अनुवर्तयितुं शक्ये। अपि अत्र पदान्तरेण प्रधान निर्देशो न सांख्याभिमतमनुमान कल्प्यं स्वतन्त्रं प्रधानम् इह निर्दि अत्र स्पष्टं न भवति। निर्दिदीक्षितम् प्रवर्तते संसार निर्दिष्टमिति स्यात्। अंत्याभिमत प्रधान निर्देशके पूर्वसूत्रानुमानिक पदे अनुवर्तयितुं शक्ये। अपि तत्र यद्यपि पूर्वसूत्रेण अस्य पूर्वसूत्रं किम्? अस्य पूर्वसूत्रं भवति पूर्वसूत्रम् आनुमानिकम् अपि एकेषामिति चेन्न शरीररूपक विन्यस्त गृहीते दर्शयति च। शरीर रूपक विन्यस्ते ग्रहीते विन्यस्त ग्रहीते दर्शयति च इति असेन सूत्रेण यद्यपि किम् अस्य शरीरं यद्यपि सिद्ध्यति पूर्वसूत्रेण अस्य अग्रे पठ्यताम्। उपासक निरसन रूप कार्यारहम। अच्छा, उपासन निरसन ननो तय। अच्छा, ये पूर्व पक्ष क्यों आसीत्?
प्रधानस्य स्थूलावस्था विशेषः शरीरम् इति सूक्ष्मावस्था वाचकपदेन तदेव स्थूलावस्थं लक्ष्यते परिशेषेण शरीर अव्यक्त पदयोः ऐकार्थ्यावश्यं भावात् इति इति भावः शरीर अव्यक्त पदयोः ऐकार्थ्यम् अवश्यम् एव स्यात् तयोरैकार्थ्यं तु अत्र न भवति ऐकार्थ्यावश्यं भावे शरीरपदम् अव्यक्तं किं न स्यात् इति शङ्कां तदर्हत्वात् इति स्तोत्रपदं पदव्याख्यानेन करोति कार्यार्हत्वात्। अग्रे पठतम् उपासना निरसन रूप कार्यारहम खलु वशीकार्य प्रदर्शक वाक्ये तत्तारम्य प्रदर्शक वाक्ये च ग्राह्यं तत्तु शरीरावस्थम् एव न सूक्ष्मावस्थम् इति न वैपरीत्य शङ्कावकाशमिति भावः। अतः शरीररूपक विन्यस्त गृहीते इत्युक्तं युक्तम् इत्युपसंहरति युक्तमेवेति तत्रैव हेतु अंतर परत्वेन उत्तरसूत्रम् अवतारयति युक्त्यन्तरम् इति सूत्र तद अधीनत्वात् अर्थवत्। शरीरूपक विन्यस्त गृहीतेः इत्युक्तं युक्तम् इति उपसंहरति युक्तम् एतत् युक्तम् एव अस्ति युक्तम् एव शरीर रूपक विन्यस्त शरीर रूपकं ये आत्मानं रचनं विद्धि इति शरीरम् आत्मानं रचनं विद्धि शरीरं रथमेव तु इत्यत्र शरीररूपकविन्यस्तग्रहणं भवति तत्र युक्तम् इत्युपसंहरति युक्तमेव युक्त्यन्तरम् आह तदधीनत्वात् तस्मिन् आत्मशरीरादिकं परमेश्वर तदधीनत्वाद् अर्थवत् अर्धवत् इति न अर्थवत् इति पदेन तयोर ऐकार्थ्यावश्यं भवे शरीर अव्यक्त पदयोः ऐकार्थ्यं यदि भवतां मते शरीरम् एव तत्र अव्यक्तम् इति इत्यस्य शरीरेण ऐकार्थ्यं स्यात् ऐकार्थ्यम् अत्र समर्थनाय ऐकार्थ्यं समर्थयितुं तदधीनत्वाद् अर्थवत् इति सूत्रं प्रवृत्तम् आत्मशरीरादिकं पठ्यताम् परमेश्वराधीनतया अर्थवत् उपासना निर्वृत्तये भवति परमेश्वरो अन्तर्यामी सर्वम् आत्मादिकं प्रेरयन्नेव योपासनोपायत्वेन वशीकार्यकाष्ठा इति प्राप्यत्वेन च सा परागतिः इति प्रोच्यते ततो अव्यक्तम् इव शरीरम् एव इति सिद्धान्तितः जीयत्वावचनात् च तत्र तदा अस्य शरीरस्य प्रधानं मात्र अव्यक्तं तदा अस्य ज्ञेयत्वम् उच्येत न च तदस्ति ततो न कापिलम् अव्यक्तं तत्र अव्यक्तम् इति पदेन कापिलम् अव्यक्तं नाभिप्रेतम् किन्तु अव्यक्तम् इति शरीरम् एव तत्र शरीरं नाम सूक्ष्मशरीरस्य अत्र प्रसङ्गः वर्तते न तु कापिलोक्तं प्रधानवाक्यं गेयत्वावचनात् गेयत्वं तत्र यतो हि गेयत्व नाम गेयत्व परः वचनं तत्र न वर्तते अवचनात् च यदि सांख्यं प्रधानमात्र अव्यक्तं तदा अस्य गेयत्वम् उच्येत न च तदस्ति प्रधानम् अत्र अव्यक्तं तदा अस्य प्रधानम् अव्यक्तम् अत्र नास्ति ततो न कापिलम् अव्यक्तम् अत्र कापिलं सांख्यमते यत् प्रधानम् एव अव्यक्तं तदत्र नास्ति यतो हि यस्य उल्लेखः मूले न प्राप्यते महता परम अव्यक्तं तु परत्वं कीदृशं स्यात् वशीकार्यत्वात् अव्यक्तस्य वशीकार्यत्वम् और महत्तत्वस्य वशीकृतत्वं वशीकार्यत्वम् और अव्यक्तस्य वशीकर्तृत्वम् उभयोः ऐक्ये सति एवं स्तुतिः न भवितुमर्हति सूत्राक्षरार्थम् उक्त्वा तस्य युक्त्यन्तरपर्यवसानप्रदर्शनाय तात्पर्यमाह परमेश्वरो अंतर्यामी इति पिताहृदे पठ्यताम् उपासनोपायत्वेन वशीकार्येषु उत्तरावधितयाः परमेश्वरः श्रुतौ उच्यते
सा काष्ठा इति तस्याः सस्य च तथात्वं सर्वान्तर्यामिना इति तत्प्रेयमाणस्य तदधीनस्यैव सतः आत्मशरीरादे उपासना निर्वर्तन रूप फलकत्वात् अतो यानि वशीकार्यण्यपेक्षया परमेश्वर सर्वोत्तरावादित्वं प्रदर्शयिषितं तेषा सर्वेषां परावधित्वं परमेश्वरः सर्वोत्तराव अधित्वं परमेश्वरस्य सर्वोत्तर अवधिः किं सा काष्ठा सा परागतिः इति वाक्यात् जी प्रदर्शयिषितुम् इच्छा प्रदर्शयिषितं तेषां सर्वेषाम् अनुवस्थानेन तदपेक्षं प्रदर्शयितुं न शक्यम् इति शरीरेषु केनचित् पदेन ग्राह्ये परिशेषाद् अव्यक्तपदेन तद्ग्रहणम् इति भावः तद्ग्रहणं शरीरग्रहणम् आगे बोल अतो व्यक्तपदेन शरीरग्रहणम् इति सूत्रस्यावृत्त्या हेत्वन्तरपरत्वम् अभिप्रेत्याः प्राप्यत्वेन च इति परमेश्वरः प्राप्यत्वेन च उच्यते सा परागति इति वशीकार्यपराभावनिरूपण प्रस्तावे प्राप्यत्ववचनं तदर्थ तदर्थतया एव अर्थवद् वक्तुम् उचितम् तदर्थतया शरीरादेव भवति च शरीर परम व्यक्तपदम् इत्यत्रोपादकस्य विच्छेदः सम्यक् क्रियताम् शरीर भवति परम च शरीरपरम् अव्यक्तपदम् इति अत्र उपपादकस्य परिशेषस्य प्रदर्शनेन तदर्थवत् तदधीनत्वात् परिशेषस्य अर्थवत् तदधीनत्वं भवति अत एव तत् अव्यक्तपदम् इति उपपादकस्य परिशेषस्य प्रदर्शनेन शरीरपरम् अव्यक्तपदं भवति अन्यथा रूपक प्रस्तावे विज्ञान सारथिर्यस्तु मनः प्रग्रहवान् नरः सो धनः पारमाप्नोति तद् विष्णोः परमं पदम् इति पारत्वेन रूपितं परमपदम् अव्यक्तपदेन गृह्यतामिति शङ्कास्पदत्वेन परिशेषः सिद्धेः तस्मात् परिशेषो उपपादनार्थ प्राप्यत्व वचन परामर्शाद् अपि शरीर परम व्यक्त पदम अवसीयत इति भावः एवं रूपक वाक्ये इंद्रियादि वशीकरण वाक्य रूप पूर्वापर ग्रंथ पर्यालोचनया सा काष्ठा सा परागति इति विषय वाक्यांतर्गत वाक्यद्वय पर्यालोचनया च न्याय विचारणायां नास्ति अत्र सांख्य तंत्र सिद्ध तत्व ग्रहण शंकावकाश इति समर्थितम् ये तु अत्र क्रमिक महद व्यक्त पुरुष श्रवण मात्र संतुष्टा श्रद्धा जड़ा मन्यन्ते इदमेव वाक्यं सांख्य तंत्रस्य मूलं भवितुम् अर्हति न ह्यवेद मूलमत्यन्ताप्त तमाह कपिलादयो महर्षयः प्रणयेयु इति तान् कत्याः सूत्र ज्ञेयत्वावचनाच् च यदि इदमेव वाक्यं सांख्यमतस्य मूलम् अभविष्यत् इदं वाक्यं ज्ञेयत्वावचनाच् अक्षरार्थ न परं किञ्चित् सा काष्ठा सा परागतिः यदि इदमेव वाक्यं सांख्यमतस्य मूलम् अभविष्यत् तत्र सांख्यशास्त्रे लिखितं यतस्माकं किं वर्तते परम श्रुतिप्रमाण श्रुतिं प्रमाणीकुर्वता अस्माकम् आचार्य कपिलेन महर्षिणा
एनं श्रुतिवाक्यं प्रमाणे कुर्वन्नेव साङ्ख्यशास्त्रं प्रणीतम् अतएव साङ्ख्यशास्त्रस्य मूले एतत् वाक्यं वर्तते इति मतम् अत्र शोकक्षमा यतोहि यदि इदमेव वाक्यं साङ्ख्यमतस्य मूलं तदा निर्गुणपुरुषान्तरज्ञानात् कैवल्यम् इति वदताम् अभिमतं प्रधानस्य मुमुक्षुज्ञेयत्वम् अपि अत्र वक्ष्यत प्रधानशास्त्रे यदि केवलं निर्गुणपुरुषस्य उपासनया ज्ञानेन यद् कैवल्यं भवति तत्र साङ्ख्याभिमतं साङ्ख्यानाम् अभिमतं प्रधानस्य मुमुक्षुज्ञेयत्वम् अत्र अवक्ष्यत ये मुमुक्षुभिः प्रधानं विज्ञेयं तदा तदत्र न उच्यते प्रधानस्य ज्ञेयत्वं नैलोक्तं साङ्ख्यशास्त्रे विभूतिविशेषप्राप्तये प्रधानस्य उपास्यत्वं तस्य च स्वतन्त्रकारणत्वम् इत्यादि च तेषाम् अभिमतम् अत्र न उच्यते अतो नैतन्मूलकं साङ्ख्यतन्त्रम् इति श्रद्धेयम् ये श्रद्धाजडेभ्यः केवलम् एकं वाक्यविशेषम् आदाय तो अस्माकं साङ्ख्यशास्त्रम् एनं श्रुतिवाक्यं पुरस्कृत्य सम्पूर्णं शास्त्र साङ्ख्यशास्त्रं महर्षि कपिलेन प्रणीतम् इति येषां प्रतिज्ञा वर्तते तत् किं तत्तु निरस्तम् न हि यन्मूलमेव शास्त्रं प्रमाणं तत्र तत्शास्त्रवर्णितं न उक्तम् इति उच्यते यन्मूलं यत् शास्त्रं यन्मूलं तत्र तन्न उक्तम् इति तत्र न उक्तं नाम महत्तत्त्वस्य उपास्यत्वं यद्वा ज्ञेयत्वं तत्र न उक्तम् अतैव अवचनात् अशब्दमस्पर्शमरूपमव्ययं तथा रमं नित्यमगन्धवच्चयत् अनादनन्तं महदा परं ध्रुवं विचाय्यतं मृत्युमुखात् प्रमुच्यते इति उत्तरं मन्त्र एव एतस्य ज्ञेयत्वं वदति तत्र अस्य न उक्तं ननु असिद्धं ज्ञेयत्वावचनम् यत्र ज्ञेयत्व अवचनं तत्र न उक्तम् अवचनात् एव तन्नास्ति अवचनात् एव साङ्ख्यमतस्य मूले न वर्तते बिलादयः किम् एनं क्रमिकमहदव्यक्तपुरुषश्रवणमात्रसन्तुष्टा श्रद्धाजनाः केवलं महदव्यक्तपुरुष इति क्रममात्रं श्रुत्वा ये तत्र श्रद्धाजनाः भवन्ति ये केवलं स्वमतस्वबुद्ध्या किमपि ऊहितुं यैः न शक्यते शास्त्रे एवं लिखितम् इत्येव पुरस्कृत्य ये तत्र अवष्टब्धाः ते भवन्ति श्रद्धाजनाः इदाग्रे पठ्यताम् अनादिनन्तं महतः परं ध्रुवं निचाय्य तं मृत्युमुखात् प्रमुच्यते इति उत्तरत्रम् अस्य पूर्वं मन्त्रे वर्तते एवं हि तस्य शेषत्वं वदति शब्दादिहीनत्वोक्त्या उक्त्या महतः परत्व उक्त्या च निचाय्य ज्ञेयस्य प्रधानत्वा अवगमात् इत्याशङ्काम् उत्थाप्य परिहरति इति ज्ञेयत्वम् अपि तत्र ज्ञेयत्वावचनात् इत्यत्र पूर्वपक्षिणा किं प्रोक्तं ज्ञेयत्वम् अपि तद्ज्ञेयत्वं कथं ज्ञेयत्वम् अपि अस्य उक्तम् अस्ति इति आशङ्क्य परिहरति यद्वा पूर्वपक्षम् अपि पूर्वपक्षस्य आत्मनः बहुज्ञत्वज्ञापनाय किं भवति पूर्वपक्षः अपि त्वया सम्यक् प्रतिपादितुं न शक्यते यतः तद्गति अस्माभिः पूर्वपक्षः अत्र प्रस्तुयते अत्र उत्तरस्त्र अग्रिमे मन्त्रे अस्य ज्ञेयत्वम् अपि प्रोक्तम् यदि साङ्ख्यं प्रधानम् अत्र अव्यक्तं तदास्य ज्ञेयत्वम् उच्येत न च तदस्ति प्रधानस्य ज्ञेयत्वम् अत्र न उक्तं ततो न कापिलम् अव्यक्तम् अत्र अव्यक्त इति पदेन कापिलम् अव्यक्तं न भवति किन्तु सिद्धान्तिना अव्यक्तं नाम शरीरं सूक्ष्मशरीरं
इत्येव अव्यक्तं भवति इति सिद्धान्तितम्। तो अत्र एका शंका यदि क्वचित् स्यात् स्फुरणादिखननन्यायेन ज्ञेयत्वम् अपि अस्य उक्तम् अस्ति इत्याशङ्क्य परिहरति अग्रिमे श्लोके अशब्दमस्पर्शमरूपमव्ययम् तथा रसं नित्यमगन्धवच्च यत् इत्यस्मिन् श्लोके अस्य ज्ञेयत्वं प्रधानस्य ज्ञेयत्वम् अपि उक्तम् इति चेत् वदति इति चेत् न प्राज्ञो हि प्रकरणात् अस्य प्रकरणं किं वर्तते और अस्य केवलम् अशब्दम् अनानिचाय्यतं मृत्युमुखात् प्रमुच्यते इति वचने नैव तत्र अव्यक्तम् अपि अत्र अव्यक्तम् अभिप्रेतम् इति वक्तुं न शक्यते इति अग्रे तन्मन्त्रः अस्यापि ज्ञेयतां वदति इति चेत् न यच्छेर्वाङ्मनसि प्राज्ञः इति प्राज्ञस्यैव प्रकृतत्वात् ये अत्र केवलं प्राज्ञस्य प्रसङ्गः यश्चेद्वाङ्मनसि प्राज्ञः तद्यच्छे शान्त आत्मनि तत्र प्राज्ञविषयत्वात् तत् अनाद्यर्थं परं ध्रुवं निचाय्य तं मृत्युमुखात् निचाय्य तं मृत्युमुखात् प्रमुच्यते इति अस्मिन् मन्त्रे तु अस्य ज्ञेयता अर्थात् अस्यापि महतः ज्ञेयत्वं नास्ति नाम केवलं भवेत् प्रधानस्य प्रसङ्गे एव नास्ति इत्याह त्रयाणामेव चैवम् उपन्यासः प्रश्नश्च तो प्रधान प्रसंग एव नास्ति अत्र प्राज्ञ इत्यस्य प्रकरणं वर्तते और अतएव अव्यक्तं शरीरमेव और अवचनात् इति ये सूत्रे ये तो स्तौत्रं यद् वर्तते तत् केनापि व्याहन्तुं न शक्यते स्तौत्रे लिखितं स्तौत्रे वर्तते अवचनात् तो अनेन तत्र न उक्तम् इत्येव स्पष्टम् तो तत्र उक्तम् उक्तम् इति यदि पूर्वपक्षस्य दुराग्रहः अत्र किं यच्छेर्वाङ्मनसि प्राज्ञः तद्यच्छे शान्तमात्मनि अत्र तु उक्तमेव महत्तत्त्वस्य ज्ञेयत्वम् उक्तं तद्ज्ञेयत्वं प्राज्ञविषयकं वर्तते न तु साङ्ख्य प्रोक्त अव्यक्तविषयत्वं प्रधानस्य प्रसङ्ग एव अत्र नास्ति तो कस्य प्रसङ्गः कस्य वर्तते प्राज्ञस्य प्रधानस्य प्रसङ्गः नास्ति प्राज्ञस्य अत्र प्रसङ्गः वर्तते त्रयाणामेव चैवम् उपन्यासः प्रश्नश्च त्रयाणाम् उपासकानामेव प्रकरणे ज्ञेयतया प्रश्नोपन्यासः क्रियते प्रधानादीनाम् अत्र प्रसङ्गः नास्ति नाम तदा तं दुर्दर्शं गूढमनुप्रविष्टं गुहाहितं गह्वरेष्ठं पुराणम् अध्यात्मयोगादिगमेन देवं मत्वा धीरो अत्रशोकौ जाति अत्र कठवल्यां कठोपनिषत् इत्यत्र उपन्यासः येयं प्रेति उपास्य उपासक उपासक उपास्य उपासक उपासना इति त्रयाणाम् उपास्य त्रयाणामेव उपास्य उपासक उपासनाम् उद्दिश्य उपास्य उपासक उपासनामेव अत्र उद्दिश्य उपन्यासः प्रश्नश्च वर्तते इति सूत्रार्थः अस्य सूत्रस्य भाष्यं शिवार्गमणिदीपिका च ततः आरभिष्यामः। ॐ पूर्णमासी शशधरहिवयः प्रस्फुरन् निस्तरङ्गम् दिव्योमस्फारणादौ रुचिविसरलसत् बिल्वक्त्रोनिमालम् आद्यस्पन्दस्वरूपी प्रथयति सकृतोङ्कारशुण्ड प्रियादृक् दन्त्यास्योऽयं घटाद्वः शमयतु दुरितम् शक्तिजन्मा गणेशः अथेदानी सृष्टिसंहारशान्त्यादि कर्मप्रसङ्गेन काल्याः देव्याः पुरा रक्तशुक्लपीतभास्वर इत्यादि चतुर्विधं यद्रूपम् ऐश्वातन्त्र्यशक्त्याः चतुर्विधं रूपं सिता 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 तृष्णा पीतसिता पीता पीता सिता ऋणश्यामा इति चतुर्विधं रूपं स्वातन्त्र्यशक्त्याः निरूपितं
तदनन्तरं सृष्टिसंहारशान्त्यादिक्रमेण सृष्टिस्थितिसंहार इत्यादिक्रमेण काल्याः सौम्यघोरशान्तादिरूपाणां धारणम् उच्यते। सौम्यता तव शिक्षया तनो सौम्यता तव शिक्षया तनो सा तथाप्यथरिरक्षया यदा सा तथाप्यथरिक्षिषा यदा विरक्षिषा यदा यक्षिषा यदा घोरता पुनरियं जीर्षया घोरता पुनरियं जिहीर्षया संस्मृतिं तवधाम निशान्तता संस्मृतिं तव धाम निशान्तता चन्द्यां याति रुद्रशिवा तनुरघोरा पापकाशिनी तया न स्तन्वा सन्तमया गिरिशन्ताविचा गशीः। एवं वर्तते। केकः तो केकः घोरः रूप घोरतरः अपरः उतो बाहुभ्यो याति रुद्रशिवा तनु घोरा पापकाशिनी एकस्तु मन्यवः घोररूपं द्वितीयः शांता मूर्ति। तो एवं भगवत्याः अपि सौम्यता सुशिक्षया सुशिक्षोन्मेषेण सृष्टिकृत्य प्राधान्येन भगवत्याः सौम्यतनोः सौम्यता भवति, सौम्यतनुर्भवति। सा तथाप्यथरिरीक्षया यदा यदानीं रिरक्षा भवति तदानीं भवति कीदृशं सा तथाप्यथरिरीक्षसा रिरीक्षिषा रक्षितुम् इच्छा रिरीक्षसा रिरक्षिषा रिरक्षिषया रिरक्षिषा रूपं भवत्या कीदृशं भवति सौम्यता सृष्टिकृत्येपि सौम्यता पालनेपि सौम्यता किन्तु संजिहीर्षायां घोररूपता। अघोरेभ्यो अथ घोरेभ्यो घोरघोरतरेभ्यः च वर्तते वही मंत्र अघोर मंत्रम अघोरेभ्यो घोरेभ्यः अघोरः घोर घोरतरेभ्यः अघोरः सौम्यः सौम्य शरीरस्य सुशिक्षया और परिपिपालिशया सौम्यम रूपम संजिहीर्षया जिहीर्षया या संजिहीर्षया तद्भवति घोरता घोररूपं संस्मृतिं तवधामि शान्तता विमर्शरूपो भगवत्याः स्मरणेन तत्र भवति भगवत्याः शान्तरूपं सौम्य शान्तयोर्कश्चित् ईषद्भेदः वर्तते। शान्तता तव धामनि शान्तता तव धाम शान्ति शान्तिरूप तव धाम शान्ति धाम भवति निवृत्ति प्रतिष्ठा तदनन्तरं विद्या निवृत्ति प्रतिष्ठा विद्या शान्तिः भवति वायुतत्वे शान्तिः शान्त्यातीत भवति आकाशः। एवं सृष्टिस्थिति प्राधान्येन भगवत्याः सौम्यरूपम् और संजिहीर्षया जिहीर्षया संहार कर्तृत्व संहार तत्व विवेक्षया भगवत्याः घोररूपम् और संस्मृति भक्तानां स्मरणादि निमित्तं ये उपास्य रूपकल्पना वर्तते तानां कार्यसिद्ध्यर्थं ब्रह्म उपास्य रूपकल्पना भवति तस्य शांत रूपं भवति स्मर्तव्यत् स्मरणेन तज्जपस्तदन्त भावनेन मातृभक्ति एव अत्र पार्यन्तिकं लक्ष्यम्। इदानीं प्रकाशपञ्जरे सर्वं भासते सर्वं व्यापके तत्त्वे पर्यन्ते लीयते वा वापि इति तथ्यं स्तुतमुखेन आचष्टि। जो प्रकाशपञ्जरे प्रकाशरूपपञ्जरे यदवा स्वप्रकाशात्मनि स्वप्रकाशात्मनः अंतर्भूतं वपुषि सर्वगे सर्वात्मकत्वं सर्वव्यापकत्वं स्पष्टमण्डनिवः यत् निपजति भास्वरे वपुषि सर्वगे तव
भास्वरे वपुः सर्वगे तव स्पष्टमण्डनिवहो निभज्यति स्पष्टमण्डनिवहो निमज्जति कालवन्यधिकृतौ शिवे तथा कालवन्यतिकृतौ शिवे यथा तत्समुल्लसति दीप्तिपञ्जरी तत्समुल्लसति दीप्तिपञ्जरे दीप्ति ही सप्रकाशात्म रूप अधिष्ठाने यद्वा आधेये आधारे भास्वरे आधारे तव वपुषि तव शरीरे सर्वगी सर्वव्यापकी सर्वगी संबुध्यंतम वर्तते भास्वरे यत्र सप्तम्यंतम संबुध्यंतम व शिवराम सलैमावहग भास्वरे अत्र संबुद्धम सप्तम्यंतम व जी संपदा भास्वरे भास्वरे इत्यत्र संबोधनम वर्तते नहीं संपदा आधारम यदि स्त्रीलिंग लिंगम तरी संबोधनम अन्यथा सप्तम्यंतम संपदा पुल्लिंगे भास्वरे पुल्लिंगे भास्वरे वपुषि नहीं समझ तब बपुष नपुंसके विशेषण सप्तम्यंतम संपदा सप्तम्यंतम आप निश्चितांग भास्वरे वपुषि यदि भास्वरे यत्र तदन्तं भास्वरे वपुषि स्वप्रकाशात्मनि आत्म शरीरे स्वप्रकाशात्म विग्रहे सर्वगी सर्वगी अत्र सर्वगी अपि वपुषि इत्यस्यैव एलमेव विशिष्यति सर्वगी सर्वगी वपुषि सर्वव्यापके शरीरे स्पष्टमण्डलिवो निवज्यति तस्मिन् स्पष्टं स्फुटं पार्थिवं प्राकृतमायीयष्टाक्तानां तत्र निवः निवज्यते संपूर्णं प्रविलीनं भवति विलीनं भवति कालवन्यधिकृतौ शिवे यथा कालवन्यधिकृतौ शिवे यथा कालवन्य कालाग्निरुद्रेण अधिकृता कालवग्नि काल कालाग्निरुद्रः कालाग्निरुद्रेण अधिकृतः यथा अग्निशिवः अधिकृतः तथा समुल्लसति यथा तत्तत् समुल्लसति दीप्तिपञ्जरे तत्र कालाग्नि कालाग्निरुद्रेण संहृतम् और तदनन्तरम् आप्यायनं सकलीकरणादिविधौ तत् सर्वं मायीयं प्राकृतं पार्थिवं मण्डलत्रयं यत् पुरा सर्वव्यापिकायाः सर्वव्यापके भगवत्याः भ्राजमाने प्रकाशात्मके सर्वव्यापके वपुषि शरीरे यत् सर्वं निमग्नम् आसीत् कालवन्यधिकृतौ शिवे कालवन्निना सर्वं संसारकृते सति तदनन्तरं सकलीकरण और आप्यायन सकलीकरणादि विधौ तत्समुल्लसति दीप्ति पंजरे दीप्ति स्वप्रकाशात्म आधारे तत्सर्वम् आहितं भवति तत्सर्वं समुल्लसति कथं समीचीनम् एवं सत्यतं सततं पंचकृत्यकारिणी उपरितने श्लोके शिक्षोन्मेष स्थित्यर्थं सौम्यरूपं संहारे रौद्ररूपं स्मरणे शान्तरूपम् अर्थात पंचकृत्यकारित्वं पंचकृत्यकारित्वे सृष्टिस्थितिलय तिरोधान अनुग्रह इत्यादि पंचकृत्यकारिणी हे मातः तब सर्वगी सर्वव्यापके सहज प्रकाशमयी वपुषि स्पष्टं सुखम् अंडानां पार्थिव प्राकृतमायीय सात्तानां निवहो भ्रातः संघः निमज्जति प्रविलीनो प्रलीनो भवति ये अंडानां तव वपुषि प्रविलापनं भवति कालवन्दौ कालाग्निरुद्रे अधिकृति अधिकारी यस्य तस्मिन् शिवे कालाग्निरुद्रे केवलं शिवैव क्रियते यतो हि कालाग्निरुद्र शिशित्वेन कालाग्निरुद्रेण दग्धं प्रपञ्चं केवलं शिवेनैव साक्षीक्रियते तत्र किं प्रोक्तं तनीयां सम्पांसुं तव चरणपङ्केरुह भवं विरिञ्चिः सञ्चिल्वन् विरचयति लोकान् विकला महत्यैनं शौरी कथयति सहस्रेण शिरसा हरस्संक्षुभ्येनं भजति भसितोद्धूलनमिति भसितोद्धूलनं यत् हरेण क्रियते इत्येव तस्य अधिकारः तत्र केवलम् अधिकृतिः अधिकारः यस्य तस्मिन् शिवे
यथा दीप्तिपञ्जरे प्रकाशपुटके तद्वस्तुपिण्डानां समूहः समुल्लसति स्वरूपत्वेन संतिष्ठति पद्ये संतिष्ठति। अस्मिन् पद्ये प्रकाशविमर्शरूप शक्ति शिवशक्त्योः प्रकाशात्मकत्वम् एव निर्धारित उभयत्रापि प्रलये ब्रह्माण्डानाम् अवस्थिति अपि तत्र एवं संगतिर्वर्तते। शिवे कालाग्नि साकारेण संहारः शक्तौ तु स्वीय स्वातन्त्र्यवशादिति शिवस्य नैयून्यम् एव परमुखापेक्षित्वात् परमुखापेक्षित्वात् शिवस्य नैयून्यम् शिवस्य किञ्चित् ईषत् नूनं शक्तौ स्वीय स्वातन्त्र्य वशात् शक्तिः स्वतन्त्रा शक्तिः केनाप्य अप्रेरिता स्वव्यापारे प्रवर्तते। शिवः किन्तु शक्त्या प्रेरितः स्वव्यापारे प्रवर्तते। अतः एव शिवस्य नैयून्यम् किञ्चित् न्यूनता शिवे वर्तते परमुखापेक्षित्वात्। तत्र स्वतन्त्रशक्तिसबलितः शिवः पञ्चचित्परायणः भवति, नो चेत् स्वप्रकाशात्मना अवतिष्ठति। यदि सदुसशिक्षोन्मेषसम्पन्नाः तर्हि सृष्टिस्थितिलयतिरोधानुग्रहस्य कृते भक्त्याः दीव्याः मुखापेक्षित्वं भवति शिवस्य। अत एव शक्तिदशा एव सर्वोत्कृष्टा जायसी इति पीडितार्थः। अत्र शक्तिरेव शिवम् अतिशेरते इति प्रतिपाद्यते। इदानीं शक्तेः त्रिरूपैः रूपं त्वं तदभिन्नत्वं च युगपदीव दिदर्शयिष्यम् पारमार्थिकरूपेण केवलं चिन्मयरूपमेव स्थितम् इति तथ्यं तन्त्रागमसिद्धान्त सिद्धं वर्णयन् प्रस्तौति। तावकं त्रिविधरूपवर्जितम् तावकं त्रिविधरूपवर्जितं गर्भितत्त्रिविधरूपमम्बिके गर्भितं त्रिविधरूपमम्बिके गर्भितत्त्रिविधरूपमम्बिके गर्भितत्त्रिविधरूपमम्बिके चिन्मयं परमरूपलक्षणम् चिन्मयं परमरूपलक्षणं मन्तरवभाति तद्बहिः रूपमन्तरवभाति तद्बहिः तद्वहिः इति मन्ये कश्चित् मुद्रणत्रुटिः वर्तते। रूपमन्तरवभाति तद्वद्बहिः तद्बहिः इत्येव अत्र छन्दो तद्वबहिः इति अत्र छन्दो भुङ्गः भवति, अर्थश्च अस्य कश्चित् न लगति। तावकं त्रिविधरूपवर्जितं त्रिविधरूपं किम्? सृष्टिस्थितिलये सृष्टिस्थितिलयात्मकं सौम्यं घोरं रूपं शान्तरूपं स्मरणादिसिद्ध्यर्थं शान्तं रूपं त्रिविधरूपं यत्र न वर्तते, अर्थात त्रिविधरूपातीतं या भवति गर्भितत्त्रिविधरूपम्। त्रिविधरूपाणां रूपेषु सतसु एव त्रिविधरूपाणां भगवत्यां निगृभीतत्वं भवति। यदि त्रिरूपामापन्ना तत्र तो भगवत्या एव त्रिविधरूपावच्छिन्नत्वं स्यात्। तो त्रिविधरूपवर्जितं त्रिविधरूपोत्तीर्णा भगवती स्वस्मिन् त्रिविधरूपं गृहीता भवति चिन्मयं परमरूपलक्षणं। तदानीं चिन्मयम् अर्थात् तत्र चैत्यस्पर्शकलङ्कवर्जितं भवति चिन्मयम् परमरूपलक्षणं। तो तादृशं रूपं क्व आभाति अन्तरवभाति तद्वद्बहिः तद्बहिः बाह्याभ्यन्तरभेदस्य शून्यत्वात्। बाह्याभ्यन्तरभेदः तत्र न भवति। तस्मिन् यत्र त्रिविधरूपं यत्र त्रिविधरूपं वर्जितं और यत्र त्रिविधरूपं भगवत्यां चिन्मय्यां त्रिविधरूपं निगिरिवहितं। तो तादृशं चिन्मयं परमरूपं जो अंतर्मुखतया अपि आभाति बहिर्मुखतया अपि बहिर्प्रसररूपेण अपि आभाति। एवं भगवत्याः उभयत्र तत्र प्रोक्तम् अंतर्मुखतया
मनसिजासु बहिःप्रसरासु च मनसिजाः भगवत्या या कला मनसिजा कला अंतरवभाति और बहिःप्रसरासु च बहिःप्रसरा कला बहिराभाति एवं चिन्मयं परम रूप लक्षणं रूपम अंतरवभाति तदेव परम चिन्मयं रूपम बहिरपि अवभाति। श्रवणम् अस्ति व्याख्यां स्वः विचारयिष्यामि। ओम नमो अम्बरार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततम्। पंचकृत्य विधायिने चिदानंद घन स्वात्मा परमार्थावासिने नम्यन्ते स्वामी गिरुणा। नमो नारायण।